पतञ्जलिभ्यः पतञ्जलिभ्यः शब्दविद्यासम्प्रदायप्रवर्तकेभ्यः नमो वंशऋषिभ्यः नमो महद्भ्यो नमो गुरुभ्यः नमो महद्भ्यो नमो गुरुभ्यः अस्मच्छ्री गुरुचरणारविन्दाभ्यां नमो नमः अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। नमस्ते भगिनी। नमस्ते। अद्य वरदराजन् महोदय न कार्यालये किञ्चित् कष्टम् अस्ति इति अस्मिन् एषः कालः तादृशः अनन्तरं किं कुर्मः श्वः आरभ्य नूतनपाठं पाठयामः वा श्वः आरभ्य अद्य किं करवामः इति चेत् ह्यः मम बहु क्षतयः अभवत् एकां सूचनां सूचयिष्यामि यथा पाठं कण्ठस्थीकरणं यथा करिष्यामः अधुना सूत्र प्रथमसूत्रादारभ्य विंशतिसूत्रपर्यन्तं दशवारं पठनीयम् आम् एतादृश करणीयम् अद्य तर्हि बहु उत्तमं भविष्यति अस्माकं कृते बहु उत्तमं भविष्यति लर्न् बै हार्ट् अपि भविष्यति कण्ठस्थीकरणमपि भविष्यति भवती दर्शिता भगिनि भवती प्रारम्भं करोति वा आमाम् आम् प्रथमसूत्रादारभ्य विंशतिसूत्रपर्यन्तम् आम् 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 अथ तृतीयः पादे द्वितीय अतः तृतीयाध्याये द्वितीयः पादः कर्मण्यण् स्वावामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरतेनुद्यमने च हरतेरनुद्यमने वयसी च आङ्गीताच्छिल्ये आङ्गीताच्छिल्ये आङ्गीताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातो संज्ञायाम् अधिकरणे शेते चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु हेतु ह्रस्वः कृण्यो हेतुताच्छील्यानुलोम्येषु विंशति अभवत् पुनः कर्मण्यण् कर्मण्यण् वावामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरतेनुद्यमने च
हरतेरनुद्यमने च नेच हरतेरनु हरतेरनुद्यपन हरतेरनुद्यमनेच वयसि च आङ्गीताच्छील्ये आङ्गीताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे शेते चरेष्टः भिक्षासेनादायनेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु अत्रयवारं पठामः कतिवारं दशवारं ओ अस्तु अस्तु दशवारं बहु उत्तमं कर्मण्यन् वा वामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गोपोष्टक हरते गापोष्टक हरतेरनुद्यमने च वयसि च वयसि च आङ्गीताच्छील्ये आङ्गीताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु कर्मण्यन् वावामश्च आतोनुपसर्गः कः सुपिस्थः आतोनुपसर्गः कः सर्गे कः ओके ए अस्ति मम पुस्तके ए नास्ति अहं करोमि आम् कृतवती आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाग्न्यः समिख्यः गापोष्टक हरतेरनुद्यमने च अम्मा हलो ఒకసారి సంత అంటే నిన్న మన కొత్త పాఠం లాగా ఇప్పుడు మీరు ఒకసారి చెప్పడం వాళ్ళు రెండు సార్లు చెప్పడం ఉంటుంది కదా మన మేము అలా ఒకసారి చెప్తే బాగుంటుంది కదా ప్రతిసారి ఆవిడ ఇబ్బంది పడుతూనే ఉన్నారు కదా లేదు లేదు అలా నిన్న చెప్పాను కదా నిన్నంటే నిన్న ఆవిడే చదివారు అనుకో ఇప్పుడు అలా చెప్పినప్పటికీ కూడా అలా చెప్పేసి వదలడమే అవుతుంది ఎవరి తప్పుని వాళ్ళు తెలుసుకోవాలంటే ఎవరంత వాళ్ళ చదివితేనే కరెక్ట్ అందుకే ఇవాళ ఇలా చెప్పాను అనమాట ఇప్పుడు మనకి టైం ఎక్కువ అయినప్పటికీ కూడా ఇలా 10 సార్లు చదవాలి మనకి పూర్తిగా ఇదవదు అందుకే చదివే విధానం ఒకటి ఇప్పుడు వేదం చదువుకున్నవాడు కాబట్టి నీకు చదివే విధానం తెలుసు అందరికీ అలా కాదు కదా అందుకని ఇవాళ ఈ ప్రయోగం అనమాట ఎక్స్పెరిమెంట్ దర్శిత आङ्गीताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे शेते चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु ताच्छील्यं वावामश्च दर्शिता भगिनी ताच्छील्यानुलोम्येषु आं भगिनि कृण्यो हेतुताच्छील्यानुलोम्येषु कर्मण्यन् वा वामश्च
आतोनुपसर्ग एकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः सम्यक् भगिनी वदतु सेकेण्ड् सेकेण्ड् सूत्रं पुनः वदतु वावामश्च सम्यगेव त्रुटिः जातः वावामश्च आतोनुपसर्गेकः सुपिस्थः प्रेदाज्ञः समिक्तः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्षः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छिल्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेते चरिष्टः भिक्षासेनादायनेषु च पुरोग्रतोग्रेषु शर्ति पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि तुनो हेतुता छिल्यानुलोम्येषु क्षम्यताम् 17th पुनः वदतु आम् आम् भिक्षासेनादायेषु च दायने अहम् उक्तवती न इदानीं भवती उक्तवती तदा मम क्षति ध्याने अवगच्छामि तत्र अहं दायनेषु उक्तवती भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतु ताच्छिल्यानुलोम्येषु ताच्छिल्यानुलोम्येषु पुरोहेतुताच्छील्यानुलोम्येषु इदानीम् एतादृशः अहं गृहे अपि अभ्यासं करोमि दश दशवारं तर्हि सम्यक् भविष्यति तदर्थमेव तदर्थमेव अद्य एवं प्रकारेण कुर्मः चेत् गृहे कथं पठनीयं कथं कण्ठस्थीकरणीयम् इति ज्ञातव्यम् इति कारणेन अहम् अद्य एवम् एक्स्पेरिमेण्ट् कण्ठस्थ भविष्यति एतादृश यदि वयं कुर्मः तर्हि अवश्यं कण्ठस्थ भविष्यति पुनः वारं वारं क्षतयः आयान्ति सम्यक् दृष्ट्वा वदतु आम् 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 कर्मण्यण वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्षः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतु ताच्छील्यानुलोम्येषु कर्मण्यण वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्षः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतु ताच्छील्यानुलोम्येषु कर्मण्यण वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्षः गापोष्टक
हरतेरनुद्यमने च वयसि च आंगितात् आंगितात् छील्ये अर्हः स्तंभकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे श्वेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु। सम्यक् भवति भगिनि? सम्यक्, अधुना बहु सम्यक् अस्ति। अस्तु। कर्मण्यण् वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाग्न्यः समिख्यः गापोष्टक हरतेरनुद्यमने च वयसि च अङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु। कर्मण्यण् वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाग्न्यः समिख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमि जपोः शमिधातोः संज्ञायाम् अधिकरणे श्वेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु। दशवाराणि जातानि वा? आम् आम्। अनन्तरं शारदा भगिनी भवती। आं भगिनि, प्रथमादारभ्य विंशति पर्यन्तं वा? न न, एकविंशतिरारभ्य एकत्रिंशति पर्यन्तम्, एक चत्वारिंशत् पर्यन्तम्। ओके ओके ओके। दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपिलिभि बलिभक्तिकर्तृचित्र क्षेत्रसङ्ख्या जङ्घा बाह्वहर्यत्तद्धनुरुषुः ररुषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपिलिभि बलिभक्तिकर्तृमित्रक्षेत्रसङ्ख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ न शब्दश्लोक कलह गाथा वैरचाटुसूत्रमन्त्रपदेषु स्तम्भशक्रतोरिन् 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 सकृतोरिन् स्तम्भशक्रतो स्वरवर्णः स्तम्भशक्रतोरिन् हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ फलेग्रहि फलेग्रहिरात्मम्भरिश्च फलेग्रहिरात्मम्भरिश्च छन्दसि वनसनरक्षिमथां येजः कश्च नासिकास्तनयोर्ध्माधेटोः नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदि उदिकूले रुजिवहोः
वहाब्रेलिहः परिमाणे पचः मितनखे मितनखे च विद्वरुषोस्तुदः विद्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः कश्च प्रियवशे वदः कश्च दिव्य सॉरी द्विषत्परयोस्तापेः वाचि यमो व्रते सर्वयोर्दारिसहोः सर्वयोर्दारिसहोः सर्वकूलाभ्र करिषे भगिनी पुनः पुनः एकविंशदारभ्य तद् विस्मृतवती क्षम्यता दिवा विभा निशा प्रभा भास्करान्तानन्दादि भास्करान्तानन्तादि दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दि किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यतद्धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरतेर् धृतिनाथयोः पशौ फले ग्रही रात्मं भरिश्च छन्दसि वन सन रक्षिमथां ये जेहकश नासिकास्तनयोर्ध्मार्धेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मद पाणिन्धमाश्च प्रियवशे वदः खच् द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दि किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यतद्धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरते धृतिनाथयो पशौ फले ग्रहिरात्मं भरिषि फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथां ये जेखश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाब्रेलिहः परिमाणे पचः मितनखे च द्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच् द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दि किं लिपि लिबि दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दि किं लिपि लिबि बलि
भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाहु हर्यत्तद् धनु ररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ चक्रतोरिन चक्रतोरिन हरतेर्द्रिति चक्रतोरिन स्तंभ चक्रतोरिन हरतेर्द्रिति नाथयो पशौ फले ग्रहिरात्मं बरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्द्माधेटो हो नाडी मुष्ट्योश्च उदिकूले रुजि वहो हो वहा ब्रे लिह है परिमाणे पच है मितनखे च विद्वरुषो स्तुदह है असूर्य ललाटयोर्दृशि तपो हो उग्रं पश्येरं मद पाणिन्धमाश्च प्रियवशे वदखच द्विषत् परयोस्तापेहे वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारांतानंतादि बहुनांदी किम लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत्तद् धनु ररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ चक्रतोरिन हरते धृति नाथयो पशौ फले ग्रहिरात्मं बरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्द्माधेटो हो नाडी मुष्ट्योश्च उदिकूले रुजि वहो हो वहा ब्रे लिह है परिमाणे पच है मित नखे च विद्वरुषो स्तुदः असूर्य ललाटयोर्दृशि तपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदखच द्विषत्परयोस्तापेः वाचि यमो व्रते विभा निशा प्रभा भास्कारांतानंदादि बहुनांदी किम लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत्तद् धनु ररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभश कृतोरिन हरते धृति नाथयो पशौ फले ग्रहिरात्मं बरिश्च छंदसि वनसन रक्षि मथां ये जे कश नासिका स्तनयोर्ध्माधेटो हो नाडी मुष्ट्योश्च उदिकूले रुजि वहो हो वहा ब्रे लिह है परिमाणे पच है मितवखे च विद्वरुषो स्तुदः असूर्य ललाटयो दृशि तपोः उग्रं पश्येरं मद पाणिन्धमाश्च प्रियवशे वदखच द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारांतानंतादि बहुनांदी किम लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत्तद् धनु ररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ चक्रतोरिन हरते धृति नाथयो पशौ फले ग्रहिरात्मं बरिश्च छंदसि वनसन रक्षिमथां छंदसि वनसन रक्षिमथां ये जे खश नासिका स्तनयोर्द्माधेटो हो नाडी मुष्ट्योश्च उदिकूले रुजि वहो हो वहा ब्रे लिह है परिमाणे पच है मितनखे च विद्वरुषो स्तुदः असूर्य ललाटयोर्दृशि तपोः
उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदःखच द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनांदी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरते धृति नाथयो पशौ फले ग्रहिरात्मं भरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्ध्माधेटोः नाडी मुष्ट्योश्च उदिकूले रुजि वहोः वहाब्रे लिहः परिमाणे पचः मितनखे च विद्वरुषोस्तुदः असूर्य ललाटयोर्दृशि तपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदःखश्च द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनांदी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरते धृति नाथयो पशो फले ग्रहिरात्मं बरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्ध्मा धेटोः नाडी मुष्ट्योश्च उदिकूले रुजि वहोः वहाब्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्य ललाटयोर्दृशि तपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदःखच द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनांदी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरते धृति नाथयो पशौ फले ग्रहिरात्मं भरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्ध्मा धेटोः नाडी मुष्ट्योश्च उदिकूले रुजि वहोः वहाब्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्य ललाटयोर्दृशि तपोः उग्रं पश्येरं मदपाणि पाणिन्धमाश्च उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदःखच द्विषत्परयोस्तापेः वाचि यमो व्रते दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनांदी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ सकृतोरिन हरते धृति नाथयो पशौ फले फले ग्रहिरात्मं भरिश्च छंदसि वनसन रक्षि मथां ये जे खश नासिका स्तनयोर्ध्मा धेटोः नाडी मुष्ट्योश्च उदिकूले रुजि वहोः वहाब्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्य ललाटयोर्दृशि तपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदःखच
द्विषत्परयोस्तापेहे वाचि यमो व्रते दिवा विभा निशा प्रभा दशवाराणि जातानि दशवाराणि जातानि खलु आई डिड नॉट काउंट जातानि माय एम वाज टू रीड वंस विदाउट एनी मिस्टेक बट स्टिल लिटिल बिट मिस्टेक्स हियर एंड देयर सम्यक् सम्यक् भणति बहु बहु उत्तम रीत्या पाठितवती कथं कंठस्थीकरणम् इति बहु लाभाय भवति न चेत् पठने किं प्रयोजनं भवति केवलं अष्टाध्यायी पठनं जातम् अनन्तरं किं किं भविष्यति तदर्थमेव कण्ठस्थीकरणं लाभाय भवति किमर्थं चेत् पूर्वसूत्रं किं पर केचन एतदपि कुर्वन्ति बैकवर्ड अपि गच्छन्ति यदा वयं संख्या मध्ये दश नव अष्ट इति गच्छामः किल कण्ठस्थीकरणानन्तरं बैकवर्ड अपि गच्छन्ति पूर्वसूत्रं किं परसूत्रं किं पञ्चसूत्रात् पूर्वं किम् अस्ति तादृशमपि जानन्ति बहु बहु धन्याः ते इदानीं तु अस्माकम् आरम्भः एव भवति अनन्तरं करिष्यामः किन्तु इदानीं तु कण्ठस्थीकरणमेव न भवति प्रयत्नं कुर्मः अग्रे करिष्यामः अनन्तरं श्रीराम महोदय भवान् यादृशः पठतु तादृश वयमपि भवता सह पठामः पूसर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेञ्च आशिते भुवः करणभावयोः संज्ञायां भृतृ वृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वानन्ते शुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलफलितनग्नान्धप्रियेषु च्वर्थेष्वच्छ्वौ अच्व्यर्थेष्वच्छ्वौ कुण्यः करणे क्ष्युन्नु कर्तरि भुवः खिष्णुत्कुकयौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजुकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ वाचियमो व्रते पूसर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भृतृ वृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वानन्ते षुडः आशिषि हनः अन्तात्यन्ताध्वदूरपार सर्वानन्ते षुडः सर्वान्तेषुडः अन्तात्यन्ताध्वदूरपार सर्वान्ते षुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकौ अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलफलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्छ्वौ कृञः करणे क्ष्युन्नु कर्तरि भुवः खिष्णुत्कुकयौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजुकृञ्चाञ्च
यदा दिशु दृशो नालोचने कैंच पूर्वयोर्दारिसहो सर्वकूलाभ्रकरीशेषु कशः मेघर्ति भयेषु क्रियः क्षेम प्रियमद्रेंच आशिते भुवकरण भावयोः संज्ञायां भ्रूत्रु वृजि धारि सहितपि दमः गमश्च अन्तात्यन्ताद्वदूरपार सर्वान्ते शुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणेक्ष्युन्न कर्तरि भुवः खिष्णुत्खुकञौ स्पृशोऽनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेम प्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भ्रूत्रु वृजि धारे सहितपि दमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वान्ते शुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणेक्ष्युन्न आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणेक्ष्युन्न कर्तरि भुवः खिष्णुच्खुकयौ स्पृशोऽनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ वाच्यमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भ्रूत्रु वृजि धारि सहितपि दमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वान्ते शुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणेक्ष्युन्न कर्तरि भुवः खिष्णुच्खुकयौ स्पृशोऽनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च ॐ पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भ्रूत्रु वृजि धारि सहितपि दमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वान्ते शुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्वर्थेष्वच्वौ कृञः करणेक्ष्युन्न कर्तरि भुवः खिष्णुच्खुकयौ स्पृशोऽनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भ्रूत्रु वृजि धारि सहितपि दमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वान्ते शुडः आशिषि हनः अपेक्लेशतमसोः
कुमार शीर्षयोर निनिहि लक्षणे जाजापत्योष्टकु अमनुष्य कर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभग स्थूल पलित नग्नांध प्रियेषु स्व्यर्थे स्वत्सु कृण्यकरणे क्षुन्न कर्तरि भुवः कृष्णुच्छुकयौ स्पृशोनुदके क्विन् स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुजुजुकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ पूः सर्वयोर्दारिसहोः पूर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कशः मेघर्तिभयेषु क्ण्यः क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुडः अन्तात्यन्ताध्वदूरपारसर्वानन्ते सर्वान्ते षुडः अन्तात्यन्ताध्वदूरपारसर्वान्ते षुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जाजापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभग स्थूल पलित नग्नांध प्रियेषु स्व्यर्थे स्वत्स्वौ कृण्यकरणे क्षुन्न कर्तरि भुवः कृष्णुच्छुकयौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च ॐ पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु क्ण्यः क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वान्ते षुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जाजापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभग स्थूल पलित नग्नांध प्रियेषु स्व्यर्थे स्वत्स्वो कृण्यकरणे क्षुन्न कर्तरि भुवः कृष्णुच्छुकयौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजुकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च वाचियमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु क्ण्यः क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः नमश्च अन्तात्यन्ताध्वदूरपारसर्वान्ते षुडः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टकु अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभग स्थूल पलित नग्नांध प्रियेषु स्वर्थे स्वत्स्वो स्व्यर्थे स्वत्स्वो कृण्यकरणे क्षुन्न कर्तरि भुवः कृष्णुच्छुकयौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च यदा दिशु दृशो नालोचने कञ्च पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु क्ण्यः क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वानन्ते षुडः आशिषि हनः अपेक्लेशतमसोः अन्तात्यन्ताध्वदूरपारसर्वान्ते षुडः తెలుగు దాంట్లో షూ అనే ఉండేసరి బాగా చదివేశాను అది అందుకని చూస్తే కానీ మళ్ళీ గుర్తు రావట్లేదు చూడకుండా చెప్తున్నాను అదే వచ్చేస్తుంది అంతాత్యంతాధ్వదూర పార సర్వాంతే షుడ ఆశిషి హనః అపేక్లేశతమసోః
కుమార శీర్షయోర్ణిని లక్షణే జాజాపత్యోష్టకు అమనుష్యకర్తృకే చ శక్తౌ హస్తిక పాటయోః పాణిఘతాడఘౌ శిల్పిని ఆఢ్య సుభగ స్థూల ఫలిత నగ్నాంధ ప్రియేషు స్వ్యర్థే స్వత్వౌ శృణ్యకర్ణేక్ష్యున్ కర్తరి భువఃఖిష్ణుత్కయౌ స్పృశోనుదకేక్విన్ ఋత్విగ్దధృక్స్రగ్దిగుష్ణిగైంచుజుకృంచాంచ యదా దిషు దృశో నాలోచనే కైంచ ఓం మే పదోసరి ఓం పూసర్వయోర్దారి సహోః సర్వకూలాభ్రకరీషేషు కశః మేఘర్తిభయేషు కృణ్యః క్షేమప్రియమద్రేణ్చ ఆశితే భువఃకర్ణభావయోః సంజ్ఞాయాం భృతృవృజిధారి సహితపిదమః గమశ్చ అంతాత్యంతాధ్వదూరపారసర్వాంతేషుడః ఆశిషి హనః అపేక్లేశతమసోః కుమారశీర్షయోర్నినిః లక్షణే జాజాపత్యోష్టకు అమనుష్యకర్తృకే చ శక్తౌ హస్తికపాటయోః పాణిఘతాడఘౌ శిల్పిని ఆఢ్యసుభగస్థూలఫలితనగ్నాంధప్రియేషు స్వర్థేష్వత్స్వౌ కృణ్యకర్ణేక్ష్యున్ కర్తరి భువఃఖిష్ణుచ్ఖుకయౌ స్పృశోనుదకేక్విన్ ఋత్విగ్దధృక్స్రగ్దిగుష్ణిగైంచుయుజుకృంచాంచ యదా దిషు దృశో నాలోచనేకైంచ ఓం. ఇలాగే స్వహ అపి ఏమమేవ కుర్మ కరిష్యామహ వా భగిని? ఆమాం భగిని. అవశిష్టాని సూత్రాణి ఏమమేవ ఏకైకః వింశతి సూత్రాణి యావత్ అనంతరం నూతనం పాఠం కరిష్యామహ. పఠనే అవధానం బహు ఆవశ్యకం. తదర్థమేవ. అస్తు సప్తనిమేషాని ఏవ. రామ్ మహోదయ్ భవాన్ అంతే యత్ వదతి తత్ ముఖపాఠేన వదతి వా దృష్ట్వా వదతి? అదృష్ట్వా ఏవ. అదృష్ట్వా పంచ ఐదు సార్లు చూడకుండా చెప్పాను, ఐదు సార్లు చూసి చెప్పాను. పంచవారాణి దృష్ట్వా వదతి. భవాన్ శీఘ్రం గచ్చతి న తదా అహం జ్ఞాతుం శక్నోమి ఇదానీం భవాన్ కంఠస్థ కృత్వా వదతి. శనైః గచ్చతి తదా జ్ఞాతం భవాన్ దృష్ట్వా వదతి. కింతు యదా శీఘ్రం గచ్చతి తదా అహం అవగతం భవాన్ వినా దృష్ట్వా వదతి. వదన సమయే దోషః భవతి ఇతి వదతి. అదృష్ట్వా వదతి చేత్ సమ్యక్ వదతి. పంచవారాణి దృష్ట్వా ఉక్తవాన్, అవశిష్టాని పంచవారాణి అదృష్ట్వా ఏవ ఉక్తవాన్. యదా సహ వదతి శనైః వదతి, దృష్ట్వా వదతి శనైః వదతి. అద్య శనైః ఉక్తవాన్. ఆమాం బహు శనైః ఉక్తవాన్, అన్యథా తో శీఘ్రం ధావతి. పాఠం లేదు అక్కడి నుంచి మంత్రాలు. నేను గుడికి వచ్చాను, ఇంకా క్లాస్ కన్నా పక్కన కూర్చున్నాను. శాంతి మంత్రం కుర్మహా? మూడవ పాదం అదే మొదటి. అథ ప్రథమాధ్యాయే తృతీయ పాద భూవాదయో ధాతవ ఉపదేశే జననాసిక ఇతు హలంత్యం న విభక్తౌ తుస్మాః ఆదిర్ని తుడవః షః ప్రత్యయస్య చుటు నసక్వదద్ధితే తస్య లోపః యథా సంఖ్యమనుదేశః సమానాం స్వరితేనాధికారః అనుదాత్తంగిత ఆత్మనే పదం భావకర్మణోః కర్తరి కర్మ వ్యతిహారే నగతి హింసార్థేభ్యః ఇతరేతరాణ్యోన్యోపపదాచ్చ నిర్విశః పరివ్యవేభ్యః క్రియః విపరాభ్యాం జేః ఆంగోదోనాశ్చ విహరణే క్రీడోను సంపరిభ్యశ్చ సమవప్రవిభ్యస్థః ప్రకాశనస్థేయాఖ్యయోశ్చ ఉదోనూర్ధ్వకర్మణి ఉపాన్మంత్రకరణే అకర్మకాచ్చ ఉద్విభ్యాం తపః ఆంగోయమహనః సమోగం మృగుచ్ఛిభ్యాం నిసమపవిభ్యోహ్వః స్పర్ధాయామాంగః
गन्धनावक्षेपन सेवन साहसिक्य प्रतियत्न प्रकथनोपयोगे शुक्रियः अधेः प्रसहने वेशब्द कर्मणः अकर्मकाच्च सम्माननोत्सञ्जनाचार्यकरण ज्ञानभृति विगणन व्ययेषु नियः कर्तृस्थे च शरीरे कर्मणि वृत्तिसर्गतायणेषु क्रमः उपपराभ्याम् आङ्ग उद्गमने वेः पादविहरणे रूपाभ्याम् समर्थाभ्याम् अनुपसर्गाद्वा अपह्नवेज्ञः अकर्मकाच्च सम्प्रतिभ्यामनाध्याने भासनोपसम्भाषा ज्ञानयत्नविमत्युपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे अनोरकर्मकात् विभाषा विप्रलापे अवाद्ग्रह समः प्रतिज्ञाने उदश्चरः सकर्मकात् समस्तृतीया युक्तात् दानश्च सा चेत् चतुर्थ्यर्थे उपाद्यमस्वकरणे ज्ञा श्रु स्मृ दृशां सनः नानोर्ज्ञः प्रत्याङ्घ्यां श्रुवः सिदेशितः मृगतेर्लुङ्लिङ्गोश्च पूर्ववत्सनः आम् प्रत्ययवत्कृणोऽनुप्रयोगस्य प्रोपाभ्याम् युजेरयज्ञपात्रेषु समः क्ष्णुवः भुजो लवने नेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने भीष्म्योर्हेतुभये वृधिवंश्योः प्रलम्भने लियः सम्माननशालिनीकरणयोश्च मिथ्योपपधात् कृण्योऽभ्यासे स्वरितङ्गितः कर्त्रभिप्राये क्रियाफले अपाद्वदः निचश्च समुदाङ्घ्योऽयमो ग्रन्थे अनुपसर्गाज्ञः विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मैपदम् अनुपराभ्यां कृञः अभिप्रत्यतिभ्यः क्षिपः प्राद्वदः परेर्मृषः व्यां परिभ्यो रमः उपाच्च विभाषाकर्मकात् बुधयुधनशजनेन्द्रुश्रुभ्योणेः निगरणचरणार्थेभ्यश्च अनावकर्मकात् चित्तवत्कर्तृकात् नपादं यां यमां यस परिमुह रुचि नृतिवद वसः वाक्यशः दुद्भ्यो लुङि वृद्ध्यस्य सनोः लुटि चक्रलुपः इति पाणिनीये सूत्रपाठे प्रथमाध्यायस्य तृतीयः पादः अथ चतुर्थः पादः आकडारादेका संज्ञा अनुपसर्गाज्ञः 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 हरिः ओम् अस्तु भवान् बाचको ఎక్కడ దాకా కంటస్థం చేస్తే మొత్తం కంటస్థం అయిపోయాయి వెనకాల రెండు రెండు పాదాలు పూర్తిగా అంటే మూడు మూడు సార్లు చెప్పాను అంతే అండి పది సార్లు కూడా చెప్పలేదు మూడు సార్లు మూడు రూల్ మూడు సార్లు పూర్తిగా మూడు రూల్ చెప్పాను రూళ్ళు పాదాలా రెండు రెండు అధ్యాయాలు మూడు మూడు సార్లు చెప్పాను అంటే మూడు రూళ్ళు అంటే ఇలా పది రూళ్ళు చెప్పలేదు మూడు రూళ్ళు చెప్పాను సరే ప్రతిరోజు అంటే రెండు రోజులకు ఒక్కసారి ఒకసారి చెప్తాను పూర్తిగా చూడకుండా స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహీసాః గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకాః సమస్తా సుఖినో భవంతు సర్వే భవంతు సుఖినః సర్వే సంతు నిరామయాః సర్వే భద్రాణి పశ్యంతు మా కశ్చిత్ దుఃఖభాగ్ భవేత్. ఓం శాంతి శాంతి శాంతి. సర్వం శ్రీ గురు చరణార్పణమస్తు.